कार्यक्रमस्य मुख्याकर्षणाः ये तेषां वाग्वचोभिः अद्य अस्मान् कृतार्थं करिष्यन्ति, ये भवन्ति अस्माकं गुरुचरणाः, सर्वदा छात्राणां हिताय ये सर्वदा चिन्तयन्ति, महान्तः संस्कृतप्रेमिणः, न्यायादिशास्त्रेषु कृतभूरि परिश्रमाः इमे आचार्याः अस्माकं वन्दनीयाः गुरवः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य न्याय विभागस्य ये अध्यक्षवर्याः भवन्ति, छात्रवत्सलाः प्रोफेसर जयमाणिक्य शास्त्री वर्याः, तेषामपि कार्यक्रमेस्मिन् हार्दं हार्दं स्वागतम्। किंच अत्र समुपस्थिताः ये छात्राः, तेषामपि कार्यक्रमे हार्दं हार्दं स्वागतम्। एवं रूपेण पूर्णरूपेण एकतन्त्रेण सर्वेषां सर्वासां च कृते स्वागतं व्याहृत्य सम्प्रति कार्यक्रमस्य प्रारम्भं कर्तुम् अहम् अनुरुन्धे। मन्याः गुरुचरणाः प्रोफेसर जयमाणिक्य शास्त्री वर्याः, मम वन्दनीयाः आचार्याः अनुरुध्यन्ते कृपया स्व आशीर्वचोभिः किंच न्यायस्य 16 पदार्थानां विषये अस्माकं कृते सम्यक् रूपेण उपदिशन्तु इति अहम् अनुरुन्धे मन्याः गुरुचरणाः प्रोफेसर जयमाणिक्य शास्त्री वर्याः। मंचे सदाशिवमये परशिवमय ललित पौष्पपर्यङ्के अधिचक्र मध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। राकाचन्द्र समान कान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाश वाग्वैभवम्। श्रीकाञ्ची नगरी विहार रसिका शोकापहन्त्री सताम् एका पुण्य परंपरा पशुपतेः आकारिणी राजते। मान्याः सभापतयः, मातृकल्पाः, राजगुरुप्रिया महाभागाः, मत्पक्षतः प्रणामाञ्जलिं समर्पयामि। मित्रमणयः अत्र विराजन्ते सरोज दास महोदयाः, एपी अध्यापकाः, अत्र जगन्नाथ विश्वविद्यालये ते छात्राः आसन्, परं तेषां बहु उत्साहः आसीत्। प्रायः बहवः चिन्तयन्ति संस्कृत भाषा माध्यमेन संस्कृत भाषा एव अलम् इति। केचन वदन्ति तत्र व्याकरणं नापेक्षते इति वदन्ति, परम अस्माकं ये सरोज महोदयाः वर्तन्ते ते वदन्ति शास्त्रमपि अपेक्षते, शास्त्रस्यापि अपेक्षा वर्तते, शास्त्रं सुसंस्कृतेन उच्यते चेदेव सम्यक् भवति इति एते चिन्तयन्ति। तदर्थं धन्यवादः अस्माभिः दीयते। अयं बालः, अस्य बहु उत्साहः वर्तते, दृष्ट्वा बहु आनन्दम् अनुभवामि। अन्येपि अत्र छात्राः वर्तन्ते, तेषामपि मत्पक्षतः स्वागतं व्याहरामि। न्यायशास्त्रस्य वैशिष्ट्यं किञ्चिदुच्यते। सर्वेपि जानन्ति चत्वारः पुरुषार्थाः प्रसिद्धाः इति। चत्वारः पुरुषार्थाः प्रसिद्धाः, धर्म अर्थ मोक्षाख्या धर्म अर्थ काम मोक्षाख्याः चत्वारः पुरुषार्थाः प्रसिद्धाः। तत्र मोक्षस्य परमपुरुषार्थत्वं सर्वेऽपि अङ्गीकुर्वन्ति। तर्हि मोक्षप्राप्तिः कथं भवति इति चेत् आत्मतत्त्वज्ञानेन भवति इत्युच्यते। तर्हि आत्मतत्त्वज्ञानं कथं भवति इति चेत् तत्र प्रतिपाद्यते पदार्थतत्त्वज्ञानेन भवति इति नैयायिकाः वदन्ति। पदार्थतत्त्वज्ञानं भवति चेदेव आत्मतत्त्वज्ञानं भवति। आत्मतत्त्वज्ञानं यदा भवति तदनन्तरमेव मोक्ष परमपुरुषार्थस्य मोक्षस्य प्राप्तिः भवति इति उपपादयन्ति। तर्हि पदार्थतत्त्वज्ञानं कथं भवति इति चेत् न्यायशास्त्रस्य अध्ययनं क्रियते चेत् पदार्थतत्त्वज्ञानं भवति। अतः ज्ञानं कदा भवति इत्युक्ते न्यायशास्त्रस्य अध्ययनं कर्तव्यं। तत्र
न्यायदर्शने तावत् षोडशपदार्थाः प्रतिपादिताः। तर्हि वैशेषिकदर्शने तावत् सप्तैव पदार्थाः, न्यायदर्शने तावत् षोडशपदार्थाः। न्यायवैशेषिकयोः समानतन्त्रत्वम् अस्माभिरङ्गीक्रियते। तर्हि कथं समन्वयः भवति इति चेत् ते उपपादयन्ति षोडशपदार्थानामपि अन्तर्भावः सप्तपदार्थेषु एव भवति इति उपपादयन्ति। तत् कथं भवति इति दिनकर्यादिषु ग्रन्थेषु प्रतिपाद्यते। तर्हि के ते षोडशपदार्थाः इति चेत् गौतमस्य सूत्रं वर्तते प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांतावयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्वज्ञानात् निःश्रेयसाधिगमः। न्यायशास्त्रस्य अध्ययनम् अवश्यं कर्तव्यम्। पूर्वं किमासीत् इत्युक्ते न्यायशास्त्रस्य व्याकरणशास्त्रस्य अध्ययनम् आदौ कुर्वन्ति, तदनन्तरमेव विशेषशास्त्राणाम् अध्ययनं भवति। इत्युक्ते वेदान्तशास्त्रस्य मीमांसाशास्त्रस्य च अध्ययनं भवति। आदौ तावत् न्यायशास्त्रस्य अध्ययनं कर्तव्यं। कुतः सामान्यशास्त्रम् इत्युच्यते। काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इत्युक्तं खलु। अतः न्यायशास्त्रस्य ज्ञानं सम्यक् भवति चेदेव वेदान्तादिशास्त्राणाम् अस्माकं गतिः भवति। अतः अत एव सर्वत्र न्यायशास्त्रस्य विनियोगः वर्तते। वैयाकरणाः अपि ये वर्तन्ते न्यायशैल्या एव पाठयन्ति। वेदान्ते तु वर्तते एव। मीमांसाशास्त्रमपि ये पाठयन्ति तेपि न्यायशैल्या एव बहुत्र समन्वयः क्रियते। न्यायशास्त्रस्य तथा बलं भवति। अतः न्यायशास्त्रस्य सम्यक् अनुभवः ज्ञानं भवतु इति अस्माकं ये सम्पादकाः वर्तन्ते सरोज महोदयाः न्यायशास्त्रस्य सम्यक् ज्ञानं भवतु इति चिन्तयन्ति। एते अध्ययनवेलायां सम्यक् पठन्ति स्म। एतेषाम् उत्साहः दृष्ट्वा ममापि मोदः भवति स्म। अत्र तर्हि तदेव उच्यते। तर्हि कथं भवति तर्हि षोडशपदार्थानामपि विचारः क्रियते। तर्हि तत्र प्रथमं किमस्ति इति चेत् प्रमाणविषये उच्यते। तर्हि तदेव प्रथमसूत्रं किमस्ति? तत् प्रमाणादि प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांतावयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्वज्ञानात् निःश्रेयसाधिगमः। षोडशपदार्थानां तत्वज्ञानं भवति चेत् तद्वारा निःश्रेयसस्य प्राप्तिः भवति। निःश्रेयसस्य इत्युक्ते अपवर्गस्य प्राप्तिः भवति। अधिगमः नाम प्राप्तिः। तर्हि प्रमाणविषये उच्यते। तर्हि अत्र किं भवति इत्युक्ते प्रयोजनम् उच्यते चेदेव अस्माकं प्रवृत्तिः भवति। प्रयोजनं नोच्यते चेत् प्रवृत्तिः न भवति। अतः तदर्थमेव सर्वत्र अनुबन्धचतुष्टयम् उच्यते। अनुबन्धचतुष्टयम् उच्यते। तर्हि अनुबन्धो नाम अनुबन्धस्य लक्षणं किमस्ति? छात्राः भवन्ति चेत् लिखन्तु। शिष्य प्रवृत्ति प्रयोजक ज्ञान विषयः। अनुबन्धो नाम शिष्य प्रवृत्ति प्रयोजक ज्ञान विषयः। शिष्य प्रवृत्ति प्रयोजक ज्ञान विषयः। विषय प्रयोजन संबंध अधिकारी। अनुबंध चतुष्टयम् इत्युच्यते। विषयः कः, प्रयोजनं किमस्ति, संबन्धः, तदनन्तरं कः अधिकारी, तत्सर्वम् अत्र विचारणीयम् अस्ति। प्रयोजनम् उच्यते चेदेव छात्राणां तत्र रुचिः भवति। प्रयोजनं नोच्यते चेत् अध्ययने इच्छा न भवति। अतः प्रयोजनमपि वक्तव्यं। तर्हि किं षोडशपदार्थानां तत्त्वज्ञानेन किं भवति, प्रयोजनं किमस्ति इति चेत् तद्वारा अपवर्गस्य प्राप्तिः भवति। तर्हि साक्षात् अपवर्गस्य प्राप्तिर्वा क्रमशः अपवर्गस्य प्राप्तिर्वा इति चेत् क्रमशः एव अपवर्गस्य प्राप्तिः। धर्म अर्थ काम मोक्षाख्याः चत्वारः। हनुमल्लङ्घनं न भवति। साक्षात् मोक्षप्राप्तिः न भवति। धर्म प्राप्तिः, तदनन्तरम् अर्थ प्राप्तिः, इच्छा,
प्राप्तिः तदनन्तरमेव मोक्षप्राप्तिः भवति इति ग्रन्थकाराः भाष्यादिषु वार्तिकेषु तथा तथा निरूपयन्ति। तर्हि प्रथमं तावत् किमस्ति इत्युक्ते प्रमाणविषये उच्यते। प्रमाणविषये भवन्तः सर्वेपि जानन्ति। तत्र प्रथमं किमस्ति इत्युक्ते प्रथमपङ्क्तिः भाष्यस्य वात्स्यायन भाष्यस्य प्रथमपङ्क्तिः का इत्युक्ते ते उपपादयन्ति प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम्। प्रमाणतः किं भवति इत्युक्ते अर्थस्य प्रतिपत्तिः भवति, अर्थविषयकज्ञानं भवति। अर्थविषयकज्ञानं सम्यक् भवति चेत् अस्माकं प्रवृत्तिः भवति, प्राप्तुं वा त्यक्तुं वा प्रवृत्तिः भवति। अतः प्रमाणम् अर्थवत्, अतः प्रमाणं प्रयोजनवत् भवति, प्रमाणं प्रयोजनवत् भवति इत्युच्यते। अन्यच्च सर्वत्र उच्यते मानाधीनतया लोके पदार्थानां व्यवस्थितिः, मानाधीनतया लोके पदार्थानां व्यवस्थितिः। प्रमाणं भवति चेदेव तद्वारा अर्थस्य प्राप्तिः भवितुमर्हति, अर्थस्य प्राप्तिः भवितुमर्हति, अर्थविषयकज्ञानं भवति, तदेव मुख्यस्य प्रयोजनं। तर्हि अत्र संशयः भवितुमर्हति, संशयः भवितुमर्हति। संशयः कथमित्युक्ते प्रमाणविषयकज्ञानं नास्ति चेदपि प्रमाणानां विनियोगः अस्माभिः क्रियते। चिन्त्यताम्, अहं तु प्रत्यक्ष प्रमाणस्य लक्षणम् अहं जानामि। इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यभिचारी व्यवसायात्मकं प्रत्यक्षम् इति प्रत्यक्षस्य लक्षणं जानामि। यः बालः प्रत्यक्षस्य लक्षणं न जानाति सोऽपि प्रमाणस्य विनियोगः सः करोति वा न वा? प्रमाणेन ज्ञानप्राप्तिः तस्य भवति वा न वा? भवत्येव। तर्हि प्रमाणविषयक अध्ययनेन को वा लाभः? को वा लाभः? अहं चक्षुषा पश्यामि, तदेव अलं। लक्षणं किमर्थम् अपेक्षते? ज्ञानं किमर्थम् अपेक्षते? चक्षुषा घटं द्रष्टुं शक्नोमि, तद्वारा घटस्य प्राप्तिः भवति। तत्सर्वं लक्षणया किमर्थं वक्तव्यं? शास्त्रेषु उपपादनं किमर्थं कर्तव्यं? तद्वारा किं वा प्रयोजनम् इति चेत् तत्र प्रतिपादयन्ति। तथा उच्यते चेत् किं भवति इत्युक्ते इतोपि समीचीनतया अस्माभिः उपपादयितुम्, इतोपि समीचीनतया अस्माकं ज्ञानं भवति। यः रिक्षाचालकः अस्ति सोऽपि किं करोति इत्युक्ते प्रमाणेन ज्ञानं प्राप्तुं शक्नोति। तर्हि यः विद्वान् भवति सोऽपि, ये विद्वांसः भवन्ति तेषामपि प्रमाणविषयकज्ञानं भवति, सोऽपि घटप्राप्तिः तस्यापि भवति, एतेषामपि घटप्राप्तिः भवत्येव। तत्र तु सामानाधिकरण्यं वर्तते एव, परं प्रमाणविषयकज्ञानं यदि समीचीनतया भवति चेत् तत्सर्वम् आत्मसाक्षात्काराय उपलभ्यते, आत्मसाक्षात्काराय उपकाराय भविष्यति। अतः प्रमाणविषयकज्ञानं नूनम् अपेक्षते। अत एव नैयायिकाः किं कुर्वन्ति इत्युक्ते न्यायशास्त्रं तावत् प्रमाणशास्त्रं, न्यायशास्त्रं तावत् प्रमाणशास्त्रम् इत्युच्यते। तर्हि प्रमाणतः किं भवति इत्युक्ते अर्थविषयकप्रतिपत्तिः भवति। अर्थविषयकप्रतिपत्तिः यदा भवति तदनन्तरमेव अस्माकं प्रवृत्तिः भवति। प्रवृत्तिः भवति इति कारणात् प्रमाणम् अर्थवत्। प्रमाणं किं भवति? अर्थवत्, प्रयोजनवत्। यदि प्रमाणं नास्ति चेत् अर्थस्य प्रतिपत्तिरपि न भवति। अर्थस्य प्रतिपत्तिः न भवति चेत् अस्माकं प्रवृत्तिरपि न भवति, अस्माकं प्रवृत्तिरपि न भवति। अतः प्रमेयविषयकज्ञानार्थं प्रमाणविषयकज्ञानं नूनम् अपेक्षते। ज्ञानं भवति चेत् विनियोगः अस्माभिः समीचीनतया कर्तुं शक्यते। चलवाणी समेषां पार्श्वे अस्ति, अस्माभिः किञ्चित् तत्र चलवाणी चालनेन किञ्चित् ज्ञानं भवति। कुत्रापि संशयः भवति, अस्माभिः किं क्रियते? यूजर् मैनुवल् एकमस्ति खलु, तद्वारा एकम् आगच्छति यूजर् मैनुवल् इति।
तदपि दृष्ट्वा अस्माभिः समीचीनतया ज्ञातुं शक्यते कथं वा अस्य विनियोगः अस्माभिः कर्तुं शक्यते इति। तथ्य इतोपि समीचीनतया तस्य विनियोगः भवति। शरीरमस्ति अस्माकं पार्श्वे, तस्य विनियोगः अस्माभिः समीचीनतया क्रियते वा सर्वदा? तद्वारा किमर्थमस्ति शरीरस्य प्राप्तिः किमर्थं भवति अस्माकं? तत्त्वज्ञानप्राप्त्यर्थमेव। पूर्वजन्म पुण्य पापवशात् कर्मवशात् भोक्तुं वयम् आगताः। पुनः अत्र सम्यक् भोगः अस्माभिः न क्रियते, दुराचरणमेव क्रियते चेत् मोक्षप्राप्तिः अस्माकं भवति वा? न भवति। अतः यूजुअल मैनुअल नूनम् अपेक्षते। अत एव प्रमाणविषयकज्ञानं सर्वदा अपेक्षते इति ते प्रतिपादयन्ति। तर्हि तदनन्तरम् उच्यते तर्हि प्रमाणमन्तरेण प्रमाणं न भवति चेत् अर्थविषयकप्रतिपत्तिः न भवति। अर्थविषयकप्रतिपत्तिः न भवति चेत् प्रवृत्तिरपि न भवति। अतः प्रमाणेन यः ज्ञाता भवति स अर्थम् उपलभ्य तमर्थम् अभीप्सति जिहासति वा? अभीप्सति। ज्ञाता किं करोति? यदि इच्छति चेत् प्रमाणेन अर्थविषयकज्ञानं भवति, यदि इच्छति चेत् स्वीकरोति, नो चेत् त्यजति। यदि रसगोलकं भवति चेत् स्वीकरोति, कण्टकं भवति चेत् दूरात् गच्छति। तदेव मुख्यं फलम्। तर्हि प्रमाणेन केषां ग्रहणं भवति इति चेत् प्रमाणार्थाः अर्थविषयकज्ञानं भवति। अर्थस्तु सुखं सुखहेतुश्च दुःखं दुःखहेतुश्च। सुखं वा भवितुमर्हति, सुखस्य हेतुर्वा भवितुमर्हति। अर्थ प्रमाणार्थाः। प्रमाणेन अर्थविषयकज्ञानं भवति खलु। ते अर्थाः कीदृशाः इति चेत् तत्र लक्षणमुच्यते भाष्ये, अर्थस्तु सुखं सुखहेतुश्च दुःखं दुःखहेतुश्च। तर्हि के अर्थाः प्रमाणार्थाः कति संख्याकाः इति चेत् तत्रैव उच्यते प्रमाणार्थाः अपरिसंख्येयाः। प्रमाणार्थाः अपरिसंख्येयाः इत्युक्ते तेषां गणना अस्माभिः कर्तुं नैव शक्याः। अस्माभिः कर्तुं नैव शक्यते। संख्या अस्माभिः वक्तुं नैव शक्यते। प्राणवृद्भेदस्य अपरिसंख्येयत्वात् जनगणना अस्माभिः क्रियते, तत् सर्वथा सत्यम् इति अस्माभिः वक्तुं शक्यते वा? अत्र जनगणना, अहं तु पुर्यां भवामि, पुर्यामपि मम गणना भवति। कदाचित् वाराणस्यां मया अध्ययनं कृतं, तत्रापि मम गणना ते कुर्वन्ति एव। आन्ध्रीयः अस्मि, तत्रापि मम गणना अस्ति। त्रिषु स्थलेषु मम गणना अस्ति। अतः जनगणना यदस्ति तत् सत्यमिति अस्माभिः वक्तुं शक्यते वा? सत्यमिति वक्तुं न शक्यते। तथैव प्राण ये जनगणना यथा सम्यक् अस्ति इति अस्माभिः वक्तुं न शक्यते, तथैव अर्थाः एतावन्तः एव इति अस्माभिः वक्तुं न शक्यते। तेषामपि गणना अस्माभिः कर्तुं नैव शक्यते। मत्कृते रसगोलकम् अर्थः भवितुमर्हति, अन्यस्य कृते अन्यत् किमपि अर्थः भवितुमर्हति। प्राणानां यथा भेदः भवति तथैव अर्थविषयकभेदः अपि भवति इति भाष्यकाराः समीचीनतया तत्र ग्रन्थे उपपादयन्ति। तर्हि तत्र उच्यते, तर्हि प्रमाणविषयक प्रमाणेन किं भवति? प्रमाणतः अर्थप्रतिपत्तिः भवति। अर्थप्रतिपत्तिः भवति चेत् प्रवृत्तिः भवति। प्रवृत्तिः भवति इति कारणात् प्रमाणं किमस्ति? प्रयोजनवत् भवति। प्रमाणं किं भवति? प्रयोजनवत् भवति इति अत्र उच्यते। तदनन्तरं किमुच्यते? प्रमाणेन ज्ञाता किं करोति? अर्थम् उपलभ्य अभीप्सति जिहासति वा? यदि इच्छति चेत् स्वीकृत्य संस्थापयति, नो चेत् नेच्छति चेत् त्यजति। कण्टकं भवति चेत् दूरात् गच्छति खलु। तर्हि प्रमाणेन कस्य ग्रहणं भवति? अर्थस्य ग्रहणं भवति, प्रमेयविषयकज्ञानं भवति। तर्हि अर्थस्य लक्षणं किमुक्तं? सुखं सुखहेतुश्च दुःखं दुःखहेतुश्च। तदनन्तरं किमुच्यते? अर्थः कति इति चेत् तत्र उच्यते तेषां गणना अस्माभिः कर्तुं न शक्यते। प्राणिनां यथा भेदः वर्तते तथा
तथैव अर्थानामपि भेदः वर्तते, तेषामपि गणना भवितुं नार्हति इति ग्रन्थे भाष्यकारैः सम्यक् निरूपि। तदनन्तरम् उच्यते, यदि प्रमाणस्य विनियोगः समीचीनतया यदि क्रियते चेत् अर्थवति च प्रमाणे प्रमाता प्रमेयं प्रमितिः इत्यर्थवन्तिः भवन्ति। अर्थवति च भाष्यपङ्क्ति वर्तते, अर्थवति च प्रमाणे प्रमाता प्रमेयं प्रमितिः इत्यर्थवन्ति भवन्ति। तर्हि तत्र शनैः शनैः उच्यते, न्यायशास्त्रं कठिनमिति बहवः चिन्तयन्ति। शनैः शनैः कठिनं तु सर्वाण्यपि शास्त्राणि कठिनान्येव। साङ्ख्यं कठिनं नास्ति वा? साङ्ख्यमपि कठिनमस्ति। तथैव वेदान्तशास्त्रमपि काठिन्यं भजन्ते। तत्र पश्यन्तु, तत्र अद्वैतसिद्धौ सामान्यतया सुलभतया अवबोधः भवति वा? न भवति। अतः किञ्चित् धैर्यम् अपेक्षते। सावधानेन शृण्वन्ति चेत् किञ्चित् किञ्चित् अवबोधः भवति। तर्हि अत्र पङ्क्तिशः मया समन्वयः क्रियते। तैः उक्तं, मित्रमणयैः सरोज महोदयैः उक्तम्, आचार्याः शनैः शनैः एव पाठः भवतु, यथा छात्राः अवगच्छन्ति तथा अवबोधः यथा तेषां भवतु, तथैव वदन्तु, त्वरा किमपि नास्ति इति। तथैव अपेक्षते भोः। शास्त्रस्य अध्ययनं तावत् शनैः शनैः एव कर्तव्यं। तत्र अस्ति खलु, शनैः शनैः धीराः समुद्रं तरन्ति इति। शनैः शनैः अध्ययनं क्रियते चेत् लाभः भवति, अवबोधः अपि भवितुम् अर्हति। तर्हि तत्र उच्यते, अर्थवति च प्रमाणे प्रमाता प्रमेयम् इत्यर्थवन्ति भवन्ति। प्रमाणस्य विनियोगः अस्माभिः सम्यक् क्रियते चेत् प्रमाता प्रमेयं प्रमितिः इत्यर्थवन्ति भवन्ति। प्रमातायाः ज्ञानं सम्यक् भवति, प्रमेय विषये संशयं न भवति, तद्विषयक अर्थज्ञानमपि सम्यक् तिष्ठति इति ग्रन्थकर्तॄणाम् अभिप्रायः। अन्यतम उपायः नास्ति। ज्ञानं कदा भवति इत्युक्ते प्रमाणबलेनैव अस्माकं ज्ञानं भवितुम् अर्हति। इदानीं कः प्रमाता, प्रमाता कः भवति, तस्य लक्षणं किमस्ति इति चेत् लिखन्तु, यस्य ईप्सा जिहासा प्रयुक्तस्य प्रवृत्तिः सः प्रमाता। यस्य ईप्सा जिहासा प्रयुक्तस्य प्रवृत्तिः स एव प्रमाता भवति। यस्य ज्ञानम् आगतं स त्यक्तुमिच्छति, नो चेत् प्राप्तुं गच्छति। त्यक्तुं गच्छति नो चेत् प्राप्तुं गच्छति, स एव भवति प्रमाता। येन अर्थं प्रमिणोति तदेव भवति प्रमाणम्। सः प्रमाता येन अर्थं प्रमिणोति तदेव भवति प्रमाणम्। अर्थः यदर्थः यो अर्थः प्रमीयते तद्भवति प्रमेयम्। घटविषयकज्ञानं जातं मम, घटं तावत् प्रमेयं भवति। घटस्य प्रमेयत्वम् अङ्गीक्रियते, घटस्य प्रमेयत्वम् अङ्गीक्रियते। यद् अर्थविज्ञानं ज्ञानम् आत्मनि तिष्ठति नैयायिकानां मते, तदेव प्रमितिः इत्युच्यते। तदेव किमुच्यते? प्रमितिः इत्युच्यते। तदनन्तरम् अत्र किमुक्तम् इति चेत्, तर्हि प्रमाता प्रमाणं प्रमेयं प्रमितिः। प्रमातायाः लक्षणं किमस्ति? यस्य ईप्सा जिहासा प्रयुक्तस्य प्रवृत्तिः भवति स एव भवति प्रमाता। येन अर्थं प्रमिणोति तदेव भवति प्रमाणम्। यो अर्थः प्रमीयते तदेव भवति प्रमेयम्। यदर्थविज्ञानं तदेव किमस्ति?
सा सा यदर्थ विज्ञानं सा प्रमितिः, यदर्थ विज्ञानं सा प्रमितिः। चतुस्रुषु च एवं अर्थतत्त्वं परिसमाप्यते। यत् यत् किमपि अस्माभिः अनुभूयते चेत् कुत्र अनुभूयते? चतुस्रुषु एव अनुभूयते। प्रमाता, प्रमाणं, प्रमेयं, प्रमितिः, तदेव अस्ति जगति, अन्यत् किमपि नास्ति। प्रमाता, प्रमाणं, प्रमेयं, प्रमितिः। शरीरात् बहिः अस्माभिः किमपि अनुभूयते वा? न। यत्किमपि सरोजः तत्र शृणोति, मातृकल्पाः विराजन्ते, कुत्र मया दृश्यते? तत्र विराजन्ते वा मम चक्षुषि विराजन्ते वा? अत्रैव विराजन्ते। शरीरात् बहिः अहं किमपि अनुभवः कर्तुम् अहं न शक्नोमि। अतः चतुस्रुषु च एवं विधासु अर्थतत्त्वं परिसमाप्यते इति भाष्यकाराः उपवादयन्ति। तर्हि तदनन्तरं मया उक्तं तत्त्वं तत्त्वं तत्त्वम् इति बहु उच्यते। तत्त्वं नाम किमस्ति इति चेत् तत्त्वस्य लक्षणम् उच्यते ग्रन्थे। लिखन्तु, भवन्तः लिखन्तु। सतश्च सद्भावः, असतश्च असद्भावः। सतश्च सद्भावः, असतश्च असद्भावः। सतश्च सद्भावः, असतश्च असद्भावः। तदेव भवति तत्त्वम्। तदेव भवति किं? तत्त्वं भवति। सत् अस्य लक्षणमुच्यते, भाष्ये लक्षणमुच्यते। कथं शृण्वन्तु, लक्षणमुच्यते, तदनन्तरं व्याख्यानमुच्यते तस्य। सत् सदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति। असच्च असदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति। सत् सदिति गृह्यमाणं, सत् भवति चेत् तत्तेव गृह्यते, असदिति न गृह्यते। यथा अस्ति तथैव गृह्यते, तदेव भवति तत्त्वम्। अन्यरीत्या सुक्तौ रजतस्य ग्रहणं गृह्यते चेत् तत्त्वं भवति वा? न भवति। सुक्तौ सुक्तिविषयकज्ञानमेव भवति चेत् तत्त्वं भवति। रजते इदं रजतमित्याकारकज्ञानं भवति चेदेव तत्त्वं भवति। रजते शुक्तिग्रहणं, शुक्ते रजतग्रहणं क्रियते चेत्, रजतस्य ग्रहणं क्रियते चेत् किं भवति? तत् तत्त्वं न भवति खलु। तदेव उच्यते सतश्च सद्भावः, असतश्च असद्भावः। तदेव तत्त्वं भवति। तर्हि अत्र पश्यतु, लक्षणे किमुक्तं? सत् सदिति गृह्यमाणं, सत् सतेव इति गृह्यते। यथा भूतं, यथा अस्ति तथा गृह्यते, यथा अस्ति तथैव लक्षणं क्रियते। सत् सदिति गृह्यमाणं यथा भूतम् अविपरीतम्, अविपरीतं, विपरीतं न गृह्यते, विपरीतं न गृह्यते। विपरीतं भवति चेत् मिथ्याज्ञानं भवति। सत् सदिति गृह्यमाणं यथा भूतम् अविपरीतं तत्त्वं भवति। तदेव तत्त्वं भवति। द्वितीयमपि लक्षणम् उक्तं। तदेव लक्षणं किमस्ति पश्यन्तु। असत् असदिति गृह्यमाणं यथा भूतम् अविपरीतं तत्त्वं भवति। असत् असदित्येव गृह्यते। यथा अस्ति नास्ति इत्येव गृह्यते। अस्ति विपरीततया न गृह्यते, यथा अस्ति तथैव गृह्यते। तदपि तत्त्वं भवति, तदपि तत्त्वं भवति। अत एव नैयायिकानां मते अभावस्यापि पदार्थत्वम् अङ्गीक्रियते। मीमांसकाः अभावस्य अधिकरणात्मकत्वम् अङ्गीकुर्वन्ति, नैयायिकाः तथा न वदन्ति। नैयायिकानां मते अभावस्यापि प्रत्यक्षतया ग्रहणं भवति, अभावस्यापि प्रत्यक्षतया ग्रहणं भवति। तदर्थं विशेष विशेषणभाव सन्निकर्षः वर्तते अस्माकं न्यायशास्त्रे।
अभावः नैयायिकानां पद यथा प्रत्यक्षेण घटस्य ग्रहणं भवति तथैव घटाभावस्यापि ग्रहणं तावत् प्रत्यक्षेणैव भवति इति नैयायिकाः अङ्गीकुर्वन्ति। अभावोऽपि नैयायिकानां मते अभावस्यापि तत्त्वम् अङ्गीक्रियते अस्माभिः। अभावस्य केचन अधिकरणात्मकत्वम् अङ्गीकुर्वन्ति, अस्माभिः तथा न, अभावस्य पृथक् सत्ता अस्ति इति अस्माभिः अङ्गीक्रियते, अस्माभिः तथा अस्माभिः अङ्गीक्रियते। तदनन्तरम् उच्यते, अत्र पुनः शङ्का भवति, अत्र शङ्का भवति, ओहो लक्षणमुक्तं, तत्त्वस्य लक्षणमुक्तं, सतश्च सद्भावः असतश्च असद्भावः इत्युक्तम्। तर्हि सतः ग्रहणं तावत् प्रमाणेन भवितुम् अर्हति, असतः ग्रहणं कथं भवति इति शङ्का। असत् अस्ति चेत् सत्ग्रहणं तावत् प्रमाणबलेन भवितुम् अर्हति। घट अस्ति इति चेत् घटविषयकज्ञानं प्रत्यक्षप्रमाणेन भवितुम् अर्हति, असद्विषयकज्ञानं कथं वा भवितुम् अर्हति इति शङ्कते अत्र ग्रन्थे। कथम् उत्तरस्य प्रमाणेनोपलब्धिः, कथम् उत्तरस्य प्रमाणेनोपलब्धिः इत्याशङ्कायां तत्र उच्यते सत्यनुपलब्धेः तद्वत् अनुपलब्धेः प्रदीपवत्। इत्युक्ते यथा दर्शकेन दीपेन गृह्यमाणे यदस्ति तदपि गृह्यते, यन्नास्ति तदपि गृह्यते। इदानीम् प्रकोष्ठे अन्धकारः अस्ति भोः, दीपप्रज्वालनम् अस्माभिः कृतम्, अत्र घटाभावः अस्ति इति यथा व्यजनम् अस्ति इति अस्माभिः ज्ञायते दर्शनेन, घटः नास्ति इत्यपि चक्षुषा अस्माभिः ज्ञातुं शक्यते। प्रकोष्ठे, प्रकोष्ठे भवामि, तत्र व्यजनम् अस्ति, कथम् अस्माभिः गृह्यते? प्रत्यक्षप्रमाणेन अस्माभिः वक्तुं शक्यते। तथैव घटाभावोऽपि वर्तते इति अस्माभिः वक्तुं शक्यते। दीपप्रज्वालनं यथा घटं दर्शयति, पटाभावमपि तथा दर्शयति। तर्हि प्रमाणं तावत् सदपि प्रकाशयति, असदपि प्रकाशयति। प्रमाणं तावत् सतः प्रकाशकं प्रमाणम् असदपि प्रकाशयति। सतः प्रकाशकं प्रमाणम् असदपि प्रकाशयति, असदपि प्रकाशयति। अतः प्रमाण विषयक ज्ञानं नूनम् अपेक्षते एव। तर्हि सूत्रं तु आदौ अस्माभिरुक्तमेव, प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास चल जाति निग्रह स्थानानां तत्वज्ञानात् निश्रेयसाधि गमः इति। तर्हि अत्र उच्यते, भवतु प्रमाण विषयक चर्चा वर्तते, तदनन्तरं प्रमेयं। प्रमेयं तावत् बहु वर्तते, बहु अस्माभिः वक्तुं शक्यते, परं ग्रन्थकारैः 12 एव उक्तम्। अग्रे 9म सूत्रे तावत् आत्म इन्द्रियार्थ प्रत्यभाव फल दुःखापवर्गास्तु प्रमेयम् इति एकं सूत्रमस्ति। तथा किमर्थम् उच्यते? बहु अस्ति खलु, प्रमेयं किमपि वा भवितुमर्हति खलु, अस्माभिरुक्तमेव, तेषां गणना अस्माभिः कर्तुं न शक्यते, अस्माभिरुक्तमेव खलु इति चेत् तत्र उच्यते 12 विषयक ज्ञानं भवति चेत् निःश्रेयसाधिगमः। यदि तेषां तत्त्वज्ञानं न भवति चेत् संसारस्य प्राप्तिः, एतेषां तत्त्वज्ञानात् मोक्षप्राप्तिः, मिथ्याज्ञानात् संसारप्राप्तिः भवति इति ग्रन्थे उपपादयन्ति। आत्मा देहे खलु
प्रमेयस्य तत्त्वज्ञानात् निःश्रेयसाधिगमः तच्चेतत् उत्तरसूत्रेण अनूद्यते। तत्सर्वं किमुच्यते? उत्तरसूत्रेण अनूद्यते इत्युक्ते नवमसूत्रे प्रतिपादयन्ति तत्सर्वम्। अतः 12 विधं प्रमेयमस्ति इति तत्र सूत्रमस्ति। आत्मशरीर इन्द्रियार्थ प्रेत्यभाव फल दुःख सुख दुःख इच्छाद्वे इति प्रेत्यभाव फल दुःखापवर्गास्तु प्रमेयम् इति सूत्रम् अग्रे वर्तते। तर्हि प्रमाण विषयक चर्चा वर्तते, तदनन्तरं प्रमेयम्। इदानीम् उच्यते 16 पदार्थानामपि अन्तर्भावः प्रमेये भवति नो चेत् प्रमाणे भवति। पृथक् प्रमाणं प्रमेयञ्च इति एवं रीत्या सूत्रं कर्तुं शक्यते अस्माभिः। प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क इतः सर्वं किमर्थम् उच्यते? ये सर्वेपि प्रमेयाः एव खलु, तत्रैव अन्तर्भावः भवितुम् अर्हति खलु। किमर्थं पृथक्तया निरूपणं किमर्थं क्रियते इत्याशङ्कायां तत्र उच्यते संशयस्य पृथक् ग्रहणं मास्तु। प्रमाणं प्रमेयम् एवं रीत्या लक्ष्यं भवतु। प्रमाणं प्रमेयश्च एवं रीत्या लक्ष्य सूत्रं भवतु। प्रमाण प्रमेय संशय प्रयोजन पृथक् वचनं, संशयस्य पृथक् वचनम् अनावश्यकम् इति पूर्वपक्षः। संशयस्य पृथक्तया ग्रहणम् अनावश्यकम् इति पूर्वपक्षः। तर्हि तत्र उच्यते तत्र संशयादीनां पृथक् वचनम् अनर्थकम्। संशयस्य पृथक् वचनम् उक्तं खलु, तद् अनर्थकं भवति, तत्र किमपि प्रयोजनं नास्ति। कुतः इति चेत् संशयादयः यथासम्भवं प्रमाणेषु प्रमेयेषु अन्तर्भवन्ति। अतः तेषां पृथक् वचनम् अनावश्यकम् इति ते उपपादयन्ति। तदानीम् उच्यते सत्यम् अङ्गीक्रियते। संशयादीनां पृथक् वचनम् अनर्थकम्। कुतः? तेषाम् अन्तर्भावः प्रमाणेषु प्रमेयेषु अन्तर्भवन्ते, यथासम्भवम् अन्तर्भवन्ति इति पूर्वपक्षः। नैयायिकः वदति सत्यमेतत् इति नैयायिकः अङ्गीकरोति। तत्र वदति परं सः उपपादयति इमास्तु चतस्रो विद्याः तत्र आनिरीक्षिकी त्रयीवार्ता दण्डनीतिश्च शाश्वती इत्यस्ति खलु। इति चतस्रो विद्याः सर्वेषामपि पृथक् प्रस्थानाः। मार्गान्तरं वर्तते। एकस्मिन्नेव मार्गे अस्माभिः गन्तुं न शक्यते। तर्हि चतुर्थीयं किं भवति? आन्वीक्षिकी भवति। इत्युक्ते पृथक् प्रस्थानाः तत्र इमास्तु चतस्रो विद्याः आन्वीक्षिकी त्रयीवार्ता दण्डनीतिश्च शाश्वती इत्यस्ति खलु। तर्हि इमास्तु चतस्रो विद्याः सर्वेपि पृथक् प्रस्थानाः। किमर्थमुक्ताः इति चेत् प्राणिनाम् अनुग्रहाय उपदिश्यन्ते। प्राणिनाम् उपरि अनुग्रहः कर्तुम् इच्छन्ति के देवाः, अतः तेषाम् अनुग्रहाय उपदिशन्ति। तर्हि न्यायशास्त्रस्य वैशिष्ट्यं किं? न्यायः कुत्र प्रवर्तते? यत्र संशयः भवति तत्रैव न्यायः प्रवर्तते। यत्र संशयः भवति तत्रैव न्यायः प्रवर्तते। तद् ज्ञापयितुमेव संशयस्य पृथक्तया सूत्रे ग्रहणमस्ति। तद् ज्ञापयितुमेव संशयस्य पृथक्तया ग्रहणमस्ति। यदि प्रमाणं प्रमेयम् इत्येवमेव उच्यते चेत् किं भवति? एतदपि वेदान्तादिशास्त्रवत् आध्यात्मविद्या एव भवति। यदि प्रमाणं प्रमेयमेव उच्यते, अत्रापि संशयादीनां पृथक् ग्रहणं न क्रियते, तर्हि
न्यायशास्त्रमपि वेदान्तशास्त्रमिव आध्यात्मविद्या एव भवति इति भाष्यकाराः वदन्ति। तर्हि इदानीं संशयः भवति, न्यायशास्त्रं किं दर्शनं नास्ति वा, न्यायशास्त्रं दर्शनं न भवति वा इति शङ्का भवितुम् अर्हति। तत्र उच्यते न्यायशास्त्रम् अपि दर्शनमेव भवति। आध्यात्मशास्त्रं तावत् द्विविधम्। आध्यात्मशास्त्रं तावत् द्विविधम्। एकं भवति उपदेशात्मकं, द्वितीयमस्ति विचारात्मकम्। एकं भवति उपदेशात्मकं, द्वितीयं भवति विचारात्मकम्। विचारात्मकम् आध्यात्मशास्त्रं तावत् न्यायशास्त्रम्। विचारः कदा भवितुम् अर्हति? यदा संशयः भवति तदानीमेव भवितुम् अर्हति। अतः संशयस्य पृथक्तया ग्रहणं कृतं सूत्रकारैः। तर्हि न्यायः कुत्र प्रवर्तते? न्यायः कुत्र प्रवर्तते? ते वदन्ति संशयिते अर्थे एव न्यायः प्रवर्तते। न्यायः कुत्र प्रवर्तते? न अनुपलब्धे न निर्णीते अर्थे न्यायः प्रवर्तते। यत्र अनुपलब्धिः, कोऽपि मूषक विषाणं नास्ति इति प्रतिषेद्धुं यतते वा? कोऽपि न प्रयत्नं न करोति। मूषक विषाणं प्रतिषेद्धुं कोऽपि यतते वा? न। अनुपलब्धे अर्थे न्यायः न प्रवर्तते। अत्र घटमस्ति, निर्णीत विषयेपि न्यायः न प्रवर्तते। अस्माकं सरोजः अत्युत्तमः, निर्णीत विषयः, तत्र कोऽपि न, तत्र संशयस्य प्रवृत्तिरेव नास्ति। न्यायः कुत्र प्रवर्तते इति चेत् संशयिते अर्थे, पर्वतो वह्निमान् वा न वा। यत्र संशयः भवति तत्रैव न्यायशास्त्रस्य प्रवृत्तिः भवति। यत्र संशयः भवति तत्रैव न्यायशास्त्रस्य प्रवृत्तिः भवति। संशयिते अर्थे एव न्यायः प्रवर्तते। संशयिते अर्थे एव न्यायः प्रवर्तते। अत एव सूत्रकारैः संशयस्य पृथक्तया ग्रहणं कृतो वर्तते। पृथक्तया ग्रहणं कृतो वर्तते। तर्हि संशयः भवति चेत् किं भवति? पक्षोऽपि भवति, प्रतिपक्षोऽपि भवति। विचारः क्रियते, पक्षे के वर्तन्ते, विपक्षे के वर्तन्ते इति। तदनन्तरं विमृश्य पक्ष प्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। लक्षणं लिखन्तु। विमृश्य पक्ष प्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। पक्षस्य विपक्षस्य विषये चर्चा भवति, तदनन्तरम् अर्थावधारणं भवति, अर्थविषयक निश्चयः भवति। तदेव निर्णयः इत्युच्यते। तदेव निर्णयः इत्युच्यते। अतः संशयस्य पृथक् ग्रहणं ग्रन्थकारैः कृतो वर्तते। तदनन्तरं प्रमाण प्रमेय संशय प्रयोजनं। प्रयोजनं किमस्ति? येन प्रयुक्तः, लक्षणं लिखन्तु। प्रयोजनस्य लक्षणं किमस्ति लिखन्तु। येन प्रयुक्तः प्रवर्तते तत् प्रयोजनम्। येन प्रयोजनं नोच्यते चेत् तत्र अस्ति खलु, प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। प्रयोजनं नोच्यते चेत् कस्यापि प्रवृत्तिरेव न भवति। येन प्रयुक्तः प्रवर्तते, येन प्रयुक्तः प्रवर्तते तदेव प्रयोजनम्। प्रयोजनम् उच्यते चेदेव लोके कार्यं भवति, नो चेत् कार्यं नोच्यते। भो कार्यं कर्तव्यमिति अस्माभिरुच्यते। कार्यं सः करोति चेत् अस्माकं किञ्चित् प्रयोजनं, सः किमर्थं करोति, अस्माभिः किमपि दीयते तस्य कृते। तेन अनेन सर्वे प्राणिनः सर्वाणि कर्माणि सर्वाश्च विद्या व्याप्ताः तदाश्रयश्च न्यायः प्रवर्तते। प्रयोजनं भवति चेदेव, तत् प्रयोजनं भवति इति कारणादेव सर्वे प्राणिनः
सर्वाणि कर्माणि सर्वाश्च विद्या व्याप्ताः तदाश्रयश्च न्यायः प्रवर्तते प्रयोजनं भवति चेदेव अध्ययनं क्रियते प्रयोजनं भवति चेदेव कार्याणि भवन्ति कर्म सः करोति तदर्थमेव सर्वेपि विद्याः मोक्ष प्राप्ति न भवति इत्युच्यते न्यायशास्त्रस्य अध्ययनेन केऽपि न्यायशास्त्रं न पठन्ति वेदांत शास्त्रस्य अध्ययनं क्रियते चेदपि मोक्ष प्राप्ति न भवति इत्युच्यते केऽपि न पठन्ति प्रयोजनं भवति चेदेव विद्यायाः अध्ययनमपि भवति कार्यमपि भवति अतः तदेव अत्र उच्यते तदाश्रयश्च न्यायः प्रवर्तते अत एव तदाश्रयश्चैव न्यायः प्रवर्तते इति कारणात् पृथक्तया प्रयोजनस्यापि विवरणं सूत्रकारैः पृथक्तया सूत्रे कृतम् इति उच्यते तर्हि पुनः पृच्छन्ति कः न्यायः न्यायः कः न्यायस्य लक्षणं किमस्ति इति चेत् तत्र उच्यते प्रमाणैः अर्थपरीक्षणं न्यायः प्रमाणैः अर्थपरीक्षणं न्यायः भवति प्रमाणैः किं क्रियते अर्थस्य परीक्षणं क्रियते परीक्षणं नाम किमस्ति परीक्षणं क्रियते परीक्षणं नाम किं भवति परीक्षा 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 किं भवति इति चेत् तत्र उच्यते लक्षितस्य लक्षणम् अस्ति वा न वा इति यद् विचारः क्रियते तदेव भवति परीक्षा लक्षितस्य लक्षणं न वा इति विचारः क्रियते चेत् तदेव भवति परीक्षा तदेव भवति परीक्षा कथं भवति इति मया एकम् उदाहरणं स्वीकृत्य मया उच्यते इदानीं द्रव्यत्व जातिमत्वं द्रव्य सामान्य लक्षणम् इत्युच्यते द्रव्यत्व जातिमत्वं द्रव्य सामान्य लक्षणम् इत्युच्यते द्रव्यत्वं यत्र भवति तदेव द्रव्यम् खलु तर्हि द्रव्यत्वं तत्र तिष्ठति वा द्रव्ये तिष्ठति वा कुत्र तिष्ठति प्रथमक्षणेपि तिष्ठति वा यदा नाशः भवति तदानीमपि तिष्ठति वा इति विचारः क्रियते खलु लक्ष्ये लक्ष्ये लक्षणमस्ति वा न वा इति विचारः क्रियते तदेव भवति परीक्षा तत्सर्वं न्यायशास्त्रे विचार्यते तत्सर्वं न्यायशास्त्रे विचार्यते अत एव तदेव प्रमाणैः अर्थपरीक्षणं न्यायः इति ग्रन्थकाराः अत्र लक्षणं वदन्ति तर्हि इदानीं यावत् अस्माभिः किं पठितम् इत्युक्ते प्रमाणं सूत्रं किमस्ति न्यायशास्त्रस्य अध्ययनं किमर्थं कर्तव्यं चत्वारः पुरुषार्थाः वर्तन्ते धर्म अर्थ काम मोक्षाख्याः मोक्षप्राप्तिः कथं भवति आत्मतत्त्वज्ञानेन भवति आत्मतत्त्वज्ञानं कथं भवति इति चेत् पदार्थतत्त्वज्ञानेन भवति पदार्थतत्त्वविषयकज्ञानं कथं भवति इति चेत् न्यायशास्त्रस्य अध्ययनं क्रियते चेत् भवति न्यायदर्शने षोडशपदार्थाः प्रतिपादिताः षोडशपदार्थविषयकज्ञानं भवति चेत् तद्वारा निःश्रेयसस्य प्राप्तिः भवति अपवर्गस्य प्राप्तिः भवति तत्र प्रथमम् आदौ किम् उक्तम् इत्युक्ते प्रमाणम् उक्तम् प्रमाणं प्रमाणतः किं भवति इत्युक्ते अर्थप्रतिपत्तिः भवति अर्थप्रतिपत्तिः भवति चेत् तद्वारा एव अर्थप्रतिपत्तिः भवति तद्वारा किं भवति इत्युक्ते प्रवृत्तिः भवति अतः प्रमाणं किमस्ति प्रयोजनवत् भवति तद्वारा अर्थविषयकज्ञानं भवति तत्र पुनः तत्त्वं नाम किम् इति चेत् सतश्च सद्भावः असतश्च असद्भावः पुनः तत्र शंका भवति सद्विषयकग्रहणं तावत् प्रमाणेन भवितुम् अर्हति असद्विषयकग्रहणं कथम् अस्माभिः क्रियते इति चेत् असद्विषयकग्रहणमपि प्रमाणेन भवति इति अस्माभिः वक्तुं शक्यते तर्हि लक्षणं तर्हि कति पदार्थाः इति चेत् षोडश पदार्थाः प्रमेयं 12 विधम् अस्ति परम् इत्युक्ते मुख्यतया बहु अस्ति परं मुख्यतया 12 विधम् उच्यते तेषां तत्त्वज्ञानात् किं भवति इत्युक्ते तत्त्वज्ञानात् किं भवति मोक्षप्राप्तिः मिथ्याज्ञानात् संसारप्राप्तिः भवति तदनन्तरं प्रमाता कः
प्रमाणं किं, प्रमेयं किं, प्रमितिः का इत्यादिकम् अस्माभिः लक्षणरूपेण अस्माभिः पठितम्। तदनन्तरम् अस्माभिः किं विचारितं, संशयस्य प्रमाणं प्रमेयम् इत्येवमेव लक्षणं भवितुमर्हति। संशयस्य पृथक् ग्रहणं सूत्रकारैः किमर्थं कृतम्? तर्हि अस्माभिरुक्तं न्यायः कुत्र प्रवर्तते इत्युक्ते संशयिते अर्थे एव न्यायः प्रवर्तते, न निर्णीते न अनुपलब्धे अर्थे न्यायः प्रवर्तते, अपि तु संशयिते अर्थे एव न्यायः प्रवर्तते। तदनन्तरं प्रयोजनस्य लक्षणमपि अस्माभिः पठितं। येन प्रयुक्तः प्रवर्तते तदेव प्रयोजनम् इति रीत्या इतोपि बहु वर्तते, परं समयाभावः, मया चिन्तितं प्रथमसूत्रस्य भाष्यं विचारयामि इति, परम् अत्र 1 घण्टां यावदेव ते उक्तवन्तः, अतः इत्युक्त्वा मया विरम्यते। इतोपि किमपि केऽपि संशयाः भवन्ति चेत्, संशयः भवति चेत् मया समाधानमपि उच्यते। धन्यवादः। धन्यवादः। धन्यवादाः आचार्याः। यदि छात्रेषु यदि केषांचित् यदि शङ्का भवति चेत् भवन्तः साक्षात् गुरुवर्यान् प्रष्टुमर्हन्ति। यदि शङ्काः सन्ति चेत् भवन्तः साक्षात् गुरुवर्यान् प्रष्टुमर्हन्ति। गुरुजी प्रणाम। संशय का लक्षण जो विमृश्य प्रतिपक्षाभ्याम अनन्तरं विमृश्य पक्ष प्रतिपक्षाभ्याम अर्थावधारणं संशयः, अर्थावधारणं संशयः, विमृश्य पक्ष प्रतिपक्षाभ्याम अर्थावधारणं संशयः। तत्र किं भवति इत्युक्ते पक्षे पक्षविषयकस्य विपक्षविषयकस्य विमर्शः भवति। तर्हि ये समीचीनतया युक्त्या प्रतिपादयन्ति तेषामेव पक्षः समीचीनः इति अस्माभिः अङ्गीक्रियते। तदनन्तरमेव निर्णयः भवति। इदानीं वादः वर्तते, आवयोः वादः, मम सरोजदास महोदयानां वादः वर्तते। सरोज महोदयाः किं कुर्वन्ति, तेषां तेषां ते वादी भवन्ति, अहं प्रतिवादी भवामि। ते हेतून् समीचीनतया हेतून् उपपादयन्ति, अहं हेत्वाभासान् प्रयुञ्जे। तर्हि तत्त्वं के उपपादयन्ति, अस्माकं सरोज महोदय, ते एव सत्यं वदन्ति इति मध्यस्थस्य संशय निवृत्तिः भवति। यः मध्यस्थः भवति तस्य संशयस्य निवृत्तिः भवति। संशयस्य निवृत्तिः भवति इत्युक्ते निश्चयस्य प्राप्तिः भवति इति अभिप्रायः, तस्य निर्णयः भवति इति अभिप्रायः। कदा भवति, वादे वादे जायते तत्त्वबोधः इत्युच्यते खलु। अस्माभिः वादः क्रियते, तेपि उपादयन्ति, अहमपि उपादयामि, त्वया श्रूयते, त्वया श्रूयते, त्वया चिन्त्यते, ओहो एते अस्माकं सरोज महोदयाः सम्यक् वदन्ति, एतेषां व्याख्यानं तावत् युक्तिपूर्वकम् अस्ति, अतः एते यद्वदन्ति तदेव अस्माभिः ग्राह्याः, तदेव निर्णयः इत्युच्यते। तदेव विमृश्य पक्ष प्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। विमृश्य पक्ष प्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः, तदेव लक्षणम्। महोदय धन्यवादः। अवगतवती खलु? बालिका किमपि पृच्छति, किम् अस्ति, मया गच्छति, पुनः स्क्रीन् तः गच्छति, प्रमुखतः प्रमाणविषयकचर्चा न तत्र प्रमाणस्य वैशिष्ट्यं किमर्थम् अङ्गीक्रियते इति वा? 16 पदार्थेषु प्रमाणस्य प्रमुखता किमर्थं स्वीक्रियते इति प्रश्नः। प्रमुखता नास्ति निर्देशे प्रमुखता इत्युक्ते सर्वेषां प्रमुखता इति नास्ति। प्रमाणशास्त्रम् इति अस्माभिरुच्यते। प्रमाणशास्त्रम् इति किमर्थम् इत्युच्यते इत्युक्ते तत्त्वस्य प्रमाणतत्त्वस्य अधिकतया विचारः वर्तते। प्रमेय विषयक इदानीं चिन्त्यताम्, इदानीं
प्राचीन दर्शने तावत् प्राचीन न्याय दर्शने तावत् किं भवति प्रमेय विषयक चर्चा अधिकतया दृश्यते प्रमेय विषयक चर्चा अधिकतया दृश्यते वैशेषिक दर्शनेपि प्रमेय विषयक चर्चा अधिकतया दृश्यते नव्य न्याये किं भवति प्रमाण विषयक चर्चा अधिकतया दृश्यते प्रमाणस्य वैशिष्ट्यं बहुवैशिष्ट्यमस्ति इति न तत्र सूत्रकारः निर्देशे यथा वचनं विग्रहः चार्थे द्वन्द्वसमासः क्रियते चेत् तत्र द्वन्द्वसमासः क्रियते चेत् एकस्य अधिकं वैशिष्ट्यमस्ति इति वा नास्ति अन्येषामपि षोडशपदार्थानामपि षोडशपदार्थेषु एकस्यापि ग्रहणम् अस्माभिः न क्रियते चेत् मोक्षप्राप्तिः न भवति प्रमाणशास्त्रं किमर्थम् उच्यते इति चेत् प्रमाणविषयक चर्चा नव्यन्याये अधिकतया दृश्यते यथा पञ्चलक्षणी अस्ति पक्षता अस्ति अवयवग्रन्थः वर्तते सिद्धान्तलक्षणमस्ति तत्र सर्वत्र किं भवति इत्युक्ते प्रमाणविषयक चर्चा अधिकतया दृश्यते प्रमेयविषयकचर्चा तावत् प्राचीनन्यायग्रन्थेषु दृश्यते प्रमाणशास्त्रमिति किमर्थम् उच्यते इति चेत् इत्युक्ते प्रमाणविषयकचर्चा अधिकतया दृश्यते इति कारणात् नव्यन्याये प्रमाणतत्त्वस्य विवरणम् अधिकतया दृश्यते इति कारणात् प्रमाणशास्त्रम् इत्यपि उच्यते तस्यैव प्रामुख्यमस्ति अन्येषां नास्ति इति नास्ति सूत्रकारैः भाष्यकारैः तथा ग्रन्थे उक्तम् अस्माभिः वक्तुं न शक्यते ग्रन्थस्य भाष्यकाराः यद् वदन्ति तत् अस्माभिः वक्तव्यम् नूनम् अङ्गीकर्तव्यमेव आं महोदय धन्यवादः शुभं शुभम् धन्यवादाः आचार्याः यतोहि सम्प्रति समयः सञ्जातः तदर्थं इतोपि अग्रे अहं वदामि ये याः मातृकल्पाः अत्र समुपस्थिताः सन्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य सदाशिव परिसरस्य सर्वदर्शन विभागस्य याः भवन्ति अध्यक्षवर्याः अहं अनुरुन्धे ताः कृपया स्व आशीर्वचोभिः अस्मान् कृतार्थयन्तु इति मान्याः मातृकल्पाः। नमः सभायै आदौ अस्य शास्त्रप्रबोध कार्यक्रमस्य संयोजकवर्याय श्रद्धेय सरोजाय तदनु छात्रेभ्यः तदनु आचार्येभ्यः डॉक्टर जयमाणिक्य जी जयमाणिक्य शास्त्री महोदयेभ्यः अभिनन्दनं विज्ञाप्य स्वकीयं यद् वक्तव्यम् उपस्थापयामि। वस्तुतः अद्य अस्माकं रविवासरेपि मुक्तः दिवसः अस्ति ओपनिंग डे अस्ति आनुअल डे अस्ति इति कृत्वा कार्यक्रमः प्रचलन् अस्ति। पृष्ठे आगत्य मया सर्वं किमपि श्रुतं कर्णे यन्त्रं निधाय पुनः अपृष्ठे आगत्य किमपि मया उच्यते सर्वं अद्यतनीयः कार्यक्रमः प्रशंसनीयः अस्ति। शास्त्र प्रबोधमधिकृत्य प्रबोध कार्यक्रमेऽस्मिन् पिजे पाटिगलना पाटिकनाले चा मित्र जाऊ चा शास्त्र प्रबोध कार्यक्रमेऽस्मिन् श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य न्याय विभागाध्यक्षी डॉक्टर जी जयमाणिक्य शास्त्री महोदय न्याय शास्त्रम् अधिकृत्य षोडश पदार्थ विमर्श इत्यादि विषयं शास्त्रीयः उपन्यासः विहितः यः छात्राणां परमोपकाराय उपकल्पितः अपि च राष्ट्रीय এটা বন্ধ করে দিয়ে যাওয়া मुटिके कहि दिए त अपि च राष्ट्रीय पात्रता परीक्षण योग्यतामपि संसाधयिष्यति इत्यत्र नास्ति संस्थितिः। वस्तुतः आचार्य यदुक्तं कर्णादं पाणिनीयं च सर्वशास्त्रोपकारकमिति इति कथनस्य अयम् अभिप्रायः व्याकरणं विना शब्दार्थ ज्ञानं न्यायशास्त्रं विना अर्थ ज्ञानं नाम वस्तु परीक्षणं वस्तु ज्ञानं वस्तु स्वरूप परिचितिः न कदाचित् भवितुम् अर्हति। न्यायशास्त्रस्यापि प्रवृत्ति विषये कथयन्तः आचार्याः
अध्यात्म शास्त्रस्य विचारशास्त्रत्वेन न्यायशास्त्रं विचारयामासु। वस्तुतः उपदेशशास्त्रम् अन्ये, विचारशास्त्राणि अन्ये। अपि च अतिसावधानतया स्वल्पीयसाकालेन प्रमाणादीनां लक्षण परीक्षण परिष्करण पूर्वकं तेषां चर्चा अस्यां संगोष्ठ्यां विहिता। यद्यपि षोडश पदार्थ विमर्श इति विषयः विशालः अस्ति, अस्य विषयस्य सम्पूर्णः उपन्यासः होरात्मके काले भवितुमर्हति। अत एव अग्रे अपि अस्मिन् विषयिणी चर्चा भवेत् इति सरोजाय अनुरोधः विद्यते अस्माकं पक्षतः। एते अपि आचार्याः तत्र औपन्यासिकाः स्युः भवेयुः इति अनुरुन्ध्य मदीयं किमपि वक्तव्यं नास्ति प्रकरणेऽस्मिन्। मया इदं किञ्चित् श्रुतं इति भागधेयं। प्रकरणेऽस्मिन् मह्यम् अवसरं दत्तवद्भ्यः सरोजप्रमुखेभ्यः हार्दं कार्तव्यम् अभिनन्दनं च विज्ञाप्य विरमामि विस्तरात्। अधिकं वक्तुम् अलं कालेन अस्माकमपि वेदिकायां प्रकरणानि प्रचलन्ति एव। अतएव सर्वेभ्यः धन्यवादाः, अभिनन्दनानि। जयतु भारतं, जयतु संस्कृतं। हार्दं हार्दं कार्तव्यम् अभिनन्दनं च छात्रेभ्यः पुनः शृण्वन्ति इति कृत्वा आचार्येभ्यः तथाभूतं महत्वपूर्णं तथ्यं तथ्यं च श्रावयन्ति अस्मान् इति। धन्यवादाः। धन्यवादाः मातृकल्पाः आचार्याः। तर्हि सम्प्रति कार्यक्रमस्य अन्तिमं सोपानं वर्तते धन्यवादस्य। वस्तुतः इमे अस्माकं आदरणीयाः, अस्माकं वन्दनीयाः आचार्याः भवन्ति। अतः किं वा धन्यवादान् वितीर्य अहं तेषां कृते अहं किं वा वदिष्यामि। तथापि औपचारिकरूपेण अत्र ये सभापति रूपेण याः मातृकल्पाः केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरस्य सर्वदर्शन विभागस्य अध्यक्षवर्याः प्रोफेसर गौरप्रिया दासवर्याः याः तासां बहूनि कार्याणि आसन्, परन्तु तथापि ताः अत्र समुपस्थिताः भूत्वा तासां वाग्वचोभिः आशीर्वचोभिश्च अस्मान् कृतार्थं कृतवन्तः इति हेतोः अहं ताभ्यः कार्तज्ञं विनिवेदयामि। पुनः ये गुरुकल्पाः, ये गुरुवर्याः, अस्माकं वन्दनीयाः आचार्याः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य न्याय विभागस्य अध्यक्षवर्याः छात्रवत्सलाः, न्यायादिशास्त्रेषु कृतभूरि परिश्रमाः आचार्याः स्वव्याख्यानैः अस्मान् कृतार्थं कृतवन्तः। अतः मत्पक्षतः, छात्राणां पक्षतः, संस्कृत विद्यार्थी विकास परिषद पक्षतः तेभ्यः धन्यवादान् कार्तज्ञान् च विनिवेद्यते। ततः परम् अत्र ये समुपस्थिताः छात्राः सोत्साहम् अत्र भागग्रहीतवन्तः तेभ्यः छात्रेभ्यः अपि धन्यवादाः। एवं प्रकारेण एकतन्त्रेण सर्वेभ्यः धन्यवादान् वितीर्य अहं कार्यक्रमस्य समाप्तिं कर्तुम् अनुरुन्धे। याः अस्माकं सभापतयः अत्र समुपस्थिताः सन्ति तासाम् अनुमत्या कार्यक्रमस्य समाप्तिः क्रियते। अतः जयतु भारतं, जयतु संस्कृतं, वन्दे संस्कृतमातरम्। धन्यवादाः। कार्यक्रमः समाप्तिं गच्छति। धन्यवादाः।